श्रीरामस्य प्रातस्मरणं प्रातस्मरामि रघुनाथमुखारविन्दं मन्दस्मितं मधुरभाषिविशालभालं कर्णावलम्बिचलकुण्डलशोभिगण्डं कर्णान्तदीर्घनयनं नयनाभिरामम् प्रातर्भजामि रघुनाथकरारविन्दं रक्षोगणाय भयदं वरदं निजेभ्यः। यद्राजसंसदि विभज्य महेशचापं सीताकरग्रहणमङ्गलमापसद्यः। प्रातर्नमामि रघुनाथपदारविन्दं वज्राङ्कुशादिशुभरेखिसुखावहं मे योगीन्द्रमानसमध्रुवतसेव्यमानं शापापहं सपदि गौतमधर्मपत्न्याः। प्रातर्वदामि वचसा रघुनाथनाम वाग्दोषहारि सकलं शमलं निहन्ति। यत्पार्वती स्वपतिना सह भोक्तुकामा प्रीत्या सहस्रहरिनाम समं जजाप। प्रातश्रये श्रुतिनुतां रघुनाथमूर्तिं नीलाम्बुजोत्पलसितेतररत्ननीलाम् आमुक्तमौक्तिकविशेषविभूषणाढ्यां ध्येयां समस्तमुनिभिर्जनमुक्तिहेतुं। यश्लोकपञ्चकमिदं प्रयतः पठेद्धि नित्यं प्रभातसमये पुरुषः प्रबुद्धः। श्रीरामकिङ्करजनेषु स एव मुख्यो भूत्वा प्रयाति हरिलोकमनन्यलभ्यम्। इति श्रीरामस्य प्रातस्मरणस्तोत्रं सम्पूर्णम्।